भाषा शिक्षण में आप सभी का हार्दिक स्वागत है। पिछले पाठ में हमने भूत कृदंत तवत्व प्रत्यय आदि के रूपों का अध्ययन किया। इस पाठ में हम फिर से पिछले पाठ के अभ्यास करेंगे और साथ में अव्यय रूपों के बारे में भी जानेंगे। नमो नमः। संस्कृत भाषा शिक्षणे भवताम हार्दम स्वागतम। पूर्वतन पाठे वयम् क्तवतु प्रत्ययान्तानां परिचयं प्राप्तवन्तः। अस्मिन् पाठे वयम् तद्विषये अभ्यासं कुर्मः। अहम् एकं वाक्यं लिखामि। बालकः विद्यालयं गतवान्। एकवचने अस्ति। बालकाः विद्यालयं गतवन्तः। एकवचनतः बहुवचनं प्रति परिवर्तनं कृतमस्ति। इदानीं एकवचनतः बहुवचनं प्रति परिवर्तनं कुर्वन्ति वा? यथा बालकः विद्यालयं गतवान्, बालकाः विद्यालयं गतवन्तः। वदन्ति अहम् एकवचनं वदामि, भवन्तः बहुवचनं वदन्तु। बालकः विद्यालयं गतवान्, बालकाः विद्यालयं गतवन्तः। युवकः योगाभ्यासं कृतवान्, युवकाः योगाभ्यासं कृतवन्तः। नर्तकः नृत्यं कृतवान्, नर्तकाः नृत्यं कृतवन्तः। अलसः निद्रां कृतवान्, अलसः निद्रां कृतवन्तः। सैनिकः जयं प्राप्तवान्, सैनिकाः जयं प्राप्तवन्तः। बालकः ग्रन्थं स्मृतवान्, बालकाः ग्रन्थं स्मृतवन्तः। उत्तमम्। एवमेव बालिका पाठं पठितवती, बालिका बालिकाः पाठं पठितवत्यः। बालिका विद्यालयं गतवती, बालिकाः विद्यालयं गतवत्यः। स्त्रीलिङ्गे एवं रूपं भवति। वयम् अभ्यासं कुर्मः। बालिका पाठं पठितवती, बालिकाः पाठं पठितवत्यः। वैद्या चिकित्सालयं गतवती, वैद्याः चिकित्सालयं गतवत्यः। सखी नगरं गतवती, सख्यः नगरं गतवत्यः। भगिनी गानं गीतवती, भगिन्यः गानं गीतवत्यः। लेखिका लेखं लिखितवती, लेखिकाः लेखं लिखितवत्यः। नटी नृत्यं कृतवती, नट्यः नृत्यं कृतवत्यः। अब आप जान गए होंगे कि पुल्लिंग में एकवचन और बहुवचन में वान वन्तः ऐसे रूप होंगे। स्त्रीलिंग में तो वती वत्यः ऐसे रूप होंगे। अहम् रामायणं महाभारतं भगवद्गीताञ्च पठामि। अहम् अन्नं पायसं
लड्डुकम् च खादामि। सुब्रह्मण्य लेखनीं करवस्त्रं च आनयतु। मया स्वीकरोतु आर्य। धन्यवादः, गच्छतु। अभिषेक आगच्छतु। भवान् करवस्त्रं लेखनीं महाभारतं च नयतु। धन्यवादः, स्वागतम्। मम गृहे माता पिता भ्राता च सन्ति। भवतः गृहे के सन्ति? मम गृहे माता पिता अग्रजः अग्रजा पितामहः च सन्ति। बहु उत्तमम्। भवत्याः गृहे के सन्ति? मम गृहे माता पिता मातामही च सन्ति। उत्तमम्। भवत्याः गृहे के सन्ति भोः? मम गृहे माता पिता पितामही अनुजा च सन्ति। बहु उत्तमम्। भवन्तः किं किं खादन्ति वदन्तु। अहं कदलीफलम् आम्रफलं मोदकं च खादामि। अहं लड्डुकं पायसं च खादामि। उत्तमम्। भवन्तः काम काम भाषां जानन्ति वदन्ति वा। अहं संस्कृतभाषां कन्नडभाषां हिन्दीभाषां आङ्ग्लभाषां च जानामि। बहु समीचीनम्। अहं संस्कृतभाषां कन्नडभाषां हिन्दीभाषां आङ्ग्लभाषां च जानामि। बहु समीचीनम्। भवन्तः किं किं कुर्वन्ति इति वदन्ति वा। अहं श्रवणं क्रीडनम् अध्ययनं च करोमि। उत्तमम्। भवती किं किं करोति? अहं पठनं योगाभ्यासं नृत्यं च करोमि। बहु समीचीनम्। इदानीं भवन्तः च योजयित्वा वाक्यानि वदन्ति वा। आम् वदामः। भवान् वदतु। अहं भोजनं चायं जलं च इच्छामि। भवान् वदतु। अहं पद्यं नद्यं नाटकं च लिखामि। बहु उत्तमम्। भवती वदतु। अहं देवालयं ग्रन्थालयं चिकित्सालयं च गच्छामि। भवती वदतु। अहं देवं गुरुं मातरं पितरं च नमामि। बहु समीचीनम्। अहं दिल्लीनगरं चेन्नैनगरम् उज्जयिनीनगरं च दृष्टवान्। भवन्तः किं किं दृष्टवन्तः? भवान् वदतु। अहं हुबळीनगरं धारवाडनगरं कल्कत्तानगरं च दृष्टवान्। उत्तमम्। अहं कल्कत्तानगरं चेन्नैनगरं मुम्बैनगरं च दृष्टवती। उत्तमम्। च समुच्चयार्थक अव्यय है। समान विभक्ति वाले शब्दों के बाद इसका प्रयोग किया जाता है। अभिषेकः कोलाहलं करोति, अतः अहं ताडयामि। मम बहु पिपासा अस्ति, अतः अहं जलं पिबामि। बहु बुभुक्षा अस्ति, अतः भोजनं करोमि। वाहने इंधनं नास्ति, अतः वाहनं न चलति। अतः उपयोगं कृत्वा वाक्यानि वदन्ति वा। भवान् वदतु। अहं विज्ञानी, अतः अहं संशोधनं करोमि। उत्तमम्। भवती वदतु। अहं परिश्रमं करोमि, अतः परीक्षायाम् उत्तम अङ्कान् प्राप्नोमि। बहु समीचीनम्। मह्यम् आसक्तिः अस्ति, अतः अहं ज्ञानं सम्पादयामि। एतद्विषये वयम् अन्यम् अभ्यासं कुर्मः, यथा गोपालः रुग्णः अस्ति, अतः
भवन्तः अग्रे पूरयन्ति यथा गोपालः रुग्णः अस्ति अतः सः शालां न गच्छति भवन्तः वदन्ति वा भवान् वदतु गोपालः रुग्णः अस्ति अतः सः निद्रां करोति उत्तमम् उपविशतु अन्यः कः वदति सुब्रह्मण्य वदतु गोपालः रुग्णः अस्ति अतः सः बहिः किमपि न खादति ओहो भवती वदतु गोपालः रुग्णः अस्ति अतः सः वैद्यालयं गच्छति उत्तमं भवती वदतु गोपालः रुग्णः अस्ति अतः सः गीतं न गायति ओहो लावण्या वदतु गोपालः रुग्णः अस्ति अतः सः न क्रीडति बहु समीचीनम् एवमेव मन्त्री आगच्छति अतः कार्यक्रमः भवति मन्त्री आगच्छति अतः जनसम्मर्दः भवति भवन्तः वदन्ति वा उत्तमं भवान् वदतु मन्त्री आगच्छति अतः आरक्षकाः सिद्धाः भवन्ति अन्या का वदति भवती वदति वा वदतु मन्त्रिः आगच्छति अतः सर्वे तं नमन्ति मन्त्रिः न मन्त्री वदति वा मन्त्री आगच्छति अतः सर्वे तं नमन्ति उत्तमं भवती वदतु मन्त्री आगच्छति अतः सभागणे सर्वे उत्तिष्ठन्ति उत्तमं परीक्षा अस्ति अतः छात्राः निद्रां न कुर्वन्ति एवं भवन्तः एकैकवाक्यं वदन्ति वदन्तु परीक्षाः अस्ति अतः सर्वे छात्राः शालाम् आगच्छन्ति उत्तमं परीक्षाः न परीक्षा अस्ति अतः वदतु भवतः वाक्यं वदतु परीक्षाः परीक्षाः अस्ति अतः सर्वे छात्राः शालाम् आगच्छन्ति परीक्षा अस्ति अतः सर्वे छात्राः दैवभक्तान् भवन्ति अत्र वदतु परीक्षा अस्ति अतः वयम् अधिकं पठामः उत्तमं परीक्षा अस्ति अतः अहं परिश्रमेण पठामि उत्तमं परीक्षा अस्ति अतः वयं सर्वे सम्यक् पठामः ओ बहु उत्तमम् एवमेव उत्सवः अस्ति अतः अहं सम्यक् मधुरं खादामि वाक्यानि वदन्ति वा कः वदति अहं वदामि हा उत्तिष्ठतु उत्सवः अस्ति अतः सर्वे जनाः उत्सुकाः भवन्ति अहं वदामि उत्सवः भवति तदा सर्वे जनाः देवालयं गच्छन्ति उत्तमम् उत्सवः अस्ति अतः सर्वे नववस्त्रं धरन्ति उत्सवः अस्ति अतः माता मोदकान् पचति उत्तमम् उत्सवः अस्ति अतः मम गृहे सर्वे जनाः पूजां कुर्वन्ति बहु समीचीनम् उत्सवः अस्ति अतः अहं देवं पूजयामि बहु उत्तमम् इसलिए इस अर्थ में अतः अव्यय का प्रयोग किया जाता है मम हस्ते नाणकम् अस्ति नाणकम् वामहस्ते अस्ति वा दक्षिणहस्ते अस्ति वा वदन्तु वामहस्ते दक्षिणहस्ते न वामहस्ते दक्षिणहस्ते नाणकम् वामहस्ते एव अस्ति अहं संस्कृतेन एव सम्भाषणं करोमि अहं देशसेवाम् एव करोमि अहं चायम् एव पिबामि मम पिता कार्यालये एव अस्ति एवम् एव उपयोगं कृत्वा वाक्यं वदन्ति कः वदति वदतु अहं सत्यमेव वदामि अहं मातुः आज्ञामेव पालयामि समीचीनम्
अहम युद्धकाले एव शस्त्राभ्यासं करोमि। हाँ वदतु। अहम गृहे एव जलं पिबामि। एवं अहम गृहे एव गायामि। अहम परीक्षा काले एव अभ्यासं करोमि। बहु उत्तमा भवति, समीचीनम्। वयम् इदानीम् अन्यम् अभ्यासं कुर्मः। यथा अहम् एकं वाक्यं लिखामि। अहम् प्रातः रोटिकां खादामि। एव अत्र एव योजयित्वा वाक्यं वदन्ति वा? यथा अहं प्रातः एव रोटिकां खादामि। सायंकाले खादन्ति वा? न। मध्याह्ने खादन्ति वा? न। कदा खादन्ति? प्रातः एव। उत्तमम्। एवमेव अन्यत्र योजयन्ति वा? योजयतु। अहं प्रातः रोटिकाम् एव खादामि। उत्तमम्। हा अहमेव प्रातः रोटिकां खादामि। उत्तमम्। अहं प्रातः रोटिकां खादामि एव। उत्तमम्। अब आप जान गए होंगे कि निश्चयार्थ में एव शब्द का प्रयोग किया जाता है। इस विषय में हम एक दृश्य देखेंगे और देखेंगे कि कैसे एव शब्द का प्रयोग किया जाता है। मालते, आम मम उपनेत्रं कुत्र अस्ति? तत्र एव अस्ति। अत्र कुत्रापि नास्ति एव खलु? तत्र एव अस्ति भोः, सम्यक् पश्यतु। अत्र नास्ति एव। अहं जानामि भोः, तत्र एव अस्ति। अत्र नास्ति एव भोः। अहो पश्यतु, अत्र एव अस्ति। ओहो, अत्र एव अस्ति किल। अस्तु, आगच्छामि। बाबा सुब्रह्मण्य, एकं वाक्यं वदतु। अहं प्रतिदिनं शालां गच्छामि। अहं न श्रुतवान्। सः किम् इति उक्तवान्? सः अहं प्रतिदिनं शालां गच्छामि इति। सः प्रतिदिनं शालां गच्छामि इति उक्तवान्। उत्तमम्। भवती एकं वाक्यं वदतु। रमा प्रतिदिनं देवालयं गच्छति। अहं न श्रुतवान् भोः। सा किम् इति उक्तवती? सा रमा प्रतिदिनं देवालयं गच्छति इति उक्तवती। उत्तमम्। वयम् इदानीम् एकम् अभ्यासं कुर्मः। अहम् एकं शब्दं लिखामि। अहं किम् इति लिखितवान्? भवान् परीक्षा इति लिखितवान्। उत्तमम्। अहं किम् इति लिखितवान्? भवान् महाराजः इति लिखितवान्। उत्तमम्। सः कर्णे किं वदति? एषः अहं शालां गच्छामि इति उक्तवान्। उत्तमम्।
सा किम इति वदति सा रामं पाठं करोति इति वदति उत्तमम् विनया सह करणे किम इति उक्तवान् एषः श्वः शाला अस्ति वा इति पृष्टवान् ओहो श्वः शाला अस्ति वा इति पृष्टवान् वा अस्तु ए सा करणे किम उक्तवती सा मम वस्त्रं नूतनं वा इति पृष्टवती वस्त्रं नूतनं वा इति पृष्टवती वा अस्तु उपविशतु साधयतु अथवा विनश्यतु इति महात्मा गांधीजी उक्तवान् कः किम् इति उक्तवान् साधयतु अथवा विनश्यतु इति महात्मा गांधी उक्तवान् इदानीं एकम् अभ्यासं कुर्मः अहं पत्राणि प्रदर्शयामि भवन्तः पत्रं दृष्ट्वा कः किं वदति इति वदन्ति वा आं वदामः शरीरमाद्यं खलु धर्मसाधनम् इति कालिदासः उक्तवान् पुनः वदन्तु शरीरमाद्यं खलु धर्मसाधनम् इति कालिदासः उक्तवान् जय जवान जय किसान इति लाल बहादुर शास्त्री उक्तवान् सहसा विदधीत न क्रिया इति भारविधि उक्तवान् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे इति श्रीकृष्णः उक्तवान् बहु उत्तमम् गृहे माता अस्ति माता सम्यक् पठतु इति वदति भवतां गृहे माता किं किम् इति उक्तवती वदन्ति वा माता अधिकं दूरदर्शनं न पश्यतु इति उक्तवती मम माता पुनः वदतु मम माता अधिकं दूरदर्शनं न पश्यतु इति उक्तवती उत्तमं गृहकार्यं करोतु इति माता उक्तवती समीचीनं गृहे अन्ये के के किं वदन्ति इति वदन्तु मम पिता सत्यं वद इति उक्तवान् अद्य मम पिता शुभं भूयात् इति उक्तवान् इति शब्द का अर्थ अब आप समझ गए होंगे वयम् इदानीं एकं सुभाषितं शृणुमः आयत्यां गुणदोषज्ञः तदात्वे क्षिप्रनिश्चयः अतीते कार्यशेषज्ञो विपदा नाभिभूयते आयत्यां गुणदोषज्ञः तदात्वे क्षिप्रनिश्चयः अतीते कार्यशेषज्ञो विपदा नाभिभूयते तस्य अर्थः एवम् अस्ति कश्चन उत्तमकार्यकर्ता कथं व्यवहारं करोति भविष्यत्काले यद् कार्यं करणीयं कार्यस्य गुणाः के अवगुणाः के इति सः चिन्तयति तदात्वे क्षिप्रनिश्चयः यदा कार्यं सन्निहितं भवति तदा अनुक्षणं निर्णयं करोति
अतीते कार्यशेषज्ञः यद् कार्यं शिष्टं भवति तस्य किम् इति चिन्तयति एवं यद् कार्यं अतीतमस्ति तत्र किं शिष्टं इति चिन्तयति विपदा नाभिभूयते जिस व्यक्ति को भले बुरे कार्यों के परिणाम के बारे में ज्ञान होता है और वह साथ में तत्काल ही निर्णय भी ले सकता है और यह भी जानता है कि कौन सा काम अभी करना बाकी है उसके जीवन में ऐसे व्यक्ति के जीवन में कभी भी किसी भी प्रकार की परेशानी नहीं आएगी